सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं। श्रीगुरुभ्यो नमः। मूकपञ्चशती स्तुतिशतकम्। पाण्डित्यं परमेश्वरि स्तुतिविदौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलत् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिच्चस्तबकत्विषेतनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परञ्ज्योतिषे। ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकम् सिन्दूरन्तचये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी पायासुः परमेश्वर प्रणयिनी पादोद्भवाः पांसवः कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारेरनुरागसिन्धुमदिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीन पराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचि प्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविदौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पताम् प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलशुषमैः तारुण्यनीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसिज
प्रागल्भ्यनाडिन्दमैः कम्पातीरचरैर्गणस्तनभरैः पुण्यांकुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजः सञ्चयपाटवेन किरणा नुष्णद्युतेर्मुष्णति काञ्चीमद्यकतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितम् कान्त्या पल्लवितं पदाम्बुरहयोः नेत्रत्विषापत्रितम् कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरदुनी नीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परन्देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापितटिनी कारुण्यपातोमयी ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भाविके रेखायत्कचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं मुहुरेति येन समहान् मेणासकः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव दाम्ना वयम् अक्ष्णोश्च स्तनयो श्रिया श्रवणयोः बाह्वोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं दुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीम्नि चकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे केलिनं कालायश्च वितस्करीं तनुरुचिं कर्णजपे लोचने तारुण्योष्मणकम्पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वाणं निजकेलिसौधसरणिं नैसर्गिकीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहो वञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरी मण्डनं पर्यायच्च विपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च ददति सौदाकरीं चातुरीं चूडालङ्क्रियमाण पङ्कजवणी वैरागमप्रदायिनी
प्रक्रिया मुग्धस्मेरमुखी गणस्तनतटी मूर्छालमध्याञ्चिता काञ्ची सीमणिकामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्षरजनी मन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनम् द्रक्ष्टामाक्षिकमाधुरी मदबर व्रीडाकरी वैकरी कामाक्षी स्वयमातनोत्यभिसृतिं वामे क्षणे वक्षणम् कालिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पातसी प्रौढध्वान्तरुचस्फुटादरमहो लौहित्यसन्ध्योदये माणिक्योपलकुण्डलां शुशिकिनी व्यामिश्रधूमश्रियः कल्याणैकभ्रुवः कटाक्षशुषमाः कामाक्षि राजन्ति ते कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचबरलसच्चन्द्रा चन्द्रावतंस सधर्मिणी कविकुलगिरस्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कंपा कंपातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिर्मूर्तिर्मनो भवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितं भ्रमरितसरित्कूलः नीलोत्पलप्रभयाभया नतजनतमः खण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसामेकः पाकप्रसूनशरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिच्छाबाः तमः परिपन्तिनः कुचभरणताः कुर्युः भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची बाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्तापिञ्च श्रीप्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविदौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविदये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखारातेः अक्षणां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्ता नानामरुन्तुदशेखराः नयनशरणैर्नेदि यांसः कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तपः फलविभ्रमाः अचरमपि शुम्दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदश सदसा मन्नं
खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चक्रं येहं क्रियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैर्दनैरुदरम्बरिः तरुणकरुणे तन्द्रा शून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटी रत्नं स्फुरत् करुणानटी विहरणकला गेहं काञ्चीपुरी मणिभूषणं जगति महतो मोह व्याधेन्द्रणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमनो दाम्ने दाम्ने वचोमय जानवी हिमगिरितटप्राग बारायाक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितयसरसक्रीडा सौदाङ्गनाय नमो नमः मरकतरुचां प्रत्या देशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारम्भवाक्यपयोनिदेहे सुचरितफलं काञ्ची बाजोजनस्य पचेलिमं हिमशिखरिणो वंशस्य एकं वतं समुपास्महे प्रणमनदिनारम्भे कम्पानदी सकितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढ प्रोद्यत्कवित्वकुमुद्वते नयति तरसा निद्रा मुद्रां नगेश्वर कन्यके शमितजडिमारम्भा कम्पातटी निकटे चरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वर प्रियनन्दिनी मम तु दिशना पीड्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्रीः पात्रीवतं सितकुन्तलां जगति शमितस्तम्भां कम्पानदिनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतं सधर्मिणी परिमलपरिपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैदे भावं शशिन्यरुणातपम् अपि च जनयन् कम्बोः लक्ष्मीम् अनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुर्वामोत् सङ्गस्थलेन रसज्ञया सरसकविता बाजा काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रैर्वचोभिरकृत्रिमैः किमिव न तुलामस्मत् चेतो महेश्वरि गाहते नयनयुगलिम् आस्माकीनां कदानुपले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशाना गणस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतं सदुरन्धराः मनसि जयशः पारम्पर्यं मरन्दजरिसुवां कविकुलगिरां कन्दं कम्पानदीतटमण्डनं मधुरललितं मत्
चक्षुर्मणीषि मनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमो लीलां नीलारविन्दविलोचनाम् दहनविलसत्पालां श्रीकामकोटिमुपास्महे करधृतलसच्चूलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकामलिके क्षणां कलालीलाशाला कविकुलवचः कैरववने शरज्योत्स्नादारा शशधर शिशुश्लाघ्यमुकुटे पुनीतेन कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिदानुष्कमहिषी नमस्तान्नम्रेभ्यः स्तनगरिमगर्वेण गुरुणा ददानेभ्यश्चूडाभरणम् अमृतस्यन्दिशिशिरं सदा वास्तव्येभ्यः सविदभुवि कम्पाख्यसरिते यशो व्यापारेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ती काचिन् मरकतरुचोणाकिमुकुटी कदम्बं चुम्बन्ति चरणनकचन्द्रांशुपटलैः तमो मुद्रां विद्रावयतु मम काञ्चीर्निलयना हरोत्सङ्ग श्रीमन् मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्दाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्मितरुचिषु तुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः स्तनाभ्याम् आनम्रा स्तबकयतु मे काङ्क्षिततरुं दृशामैषाणीनां सुकृतफलपाण्डित्यगरिमा कृपादारा द्रोणी कृपणदिशणानां प्रणमताम् निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्चीलीला परिचयवती पर्वतसुता गिराम्नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेशां विषमशरवीरध्वजपटी सखी कम्पा नद्याः पदहसितपादोजयुगली पुराणी पायान्नः पुरमतन साम्राज्य पदवी दरिद्राणां मध्ये दरदलिततापिच्च सुषमाः स्तनाभोगकान्ताः तरुणहरिणां काङ्कितकचाः हरादीनानाना विबुधमुकुटी चुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्ते मा त्वयि मम गिरां देवि मनसः नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणाते कामाक्षि भ्रमरसुषमा शिक्षण गुरुः कटाक्षव्याक्षेपः मम भवतु मोक्षाय विपदाम् नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी
सरिद्वीची नीची करणपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरस्तान् मम रुजां प्रचारस्ते कम्पा तटविहृति सम्पादिनि दृशोः इमां याञ्चामूरीकुरु सपदि दूरीकुरु तमः परिपाकं मत्कं सपदि बुधलोकञ्च नय माम् उदञ्चन्ति काञ्ची नगरनिलये त्वत्करुणया समृद्धा वाग्दाटी परिहसितमाध्वी कवयताम् उपादत्ते मार प्रतिभटजटाजूटमुकुटी कुटीरोल्लासिन्याः शतमकतटिन्या जयपटी श्रियं विद्यां दद्यात् जननि नमतां कीर्तिममितां सुपुत्रान् प्रादत्ते तव जटिति कामाक्षि करुणा त्रिलोक्यामादिक्यं त्रिपुरपरिपन्ति प्रणयिनी प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सदालोलं नीलं चिकुरजितलोलम्बनिकरं गिरां दूरं स्मेरं धृतशशिकिशोरं पशुपतेः दृशां योग्यं भोग्यं तुहिनगिरिभाग्यं विजयते गणश्यामान् कामान्तक महिषि कामाक्षि मधुरान् दृशां पातानेतान् अमृतजलशीतान् अनुपमान् भवोत्पाते बीते मयि वितरणाते दृढभवन् मनःशोके मूके हिमगिरिपताके करुणया नतानां मन्दानां भवनिगलबन्धाकुलधियां महान्द्यं रुन्दाणाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायाः तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमतन जीवातु कलिकां पराविद्या हृद्याश्रित मदन विद्यामरकत प्रभानीला लीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनत पौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्ताख्यामत्कं कबलयति हाहन्त हरिणे हठात् संविद्रूपं हरमहिषि सस्याङ्कुरमसौ कटाक्षव्याक्षेप प्रकटहरिपाषाणपटलैः इमामुच्चैरुच्चाटय झटिति कामाक्षि कृपया बुधे वा मूके वा तव पतति यस्मिन् क्षणमसौ कटाक्षः कामाक्षी प्रकटजडिमक्षोदपटिमा कतङ्कारं नास्मै करमुकुलचूडालमुकुटाः नमो वाकं ब्रूयुः नमुचि परिपन्ति प्रभृतयः प्रतीचीं पश्यामः प्रकटरुचिनिवारकमणि प्रभासद्रीचीनां प्रदलितषडाधारकमलां चरन्तीं सौषुम्णे पतिपरपवेन्दुप्रविगलत् सुधार्द्रां कामाक्षीं परिणतपरञ्ज्योतिरुदयां जम्बाराति प्रभृतिमुकुटीः पादयोः पीठयन्ति गुम्पान् वाचां कविजनकृतान् स्वैरमारामयन्ति शम्पालक्ष्मीं मणिगणरुचा पाटलैः
प्रापयन्ति कम्पातीरे कविपरिषदां जृम्भते भाग्यसीमा चन्द्रापीडां चतुरवदनां चञ्चलापाङ्गलीलां कुन्दस्मेरां कुचभरणतां कुन्तलोद्धूतभृङ्गां मारारातेर्मदनशिखिनं मांसलं दीपयन्तीं कामाक्षीं तां कविकुलगिरां कल्पवल्लीम् उपासे कालाम्बोधप्रकरसुषमां कान्तिभिस्तर्जयन्ती कल्याणानाम् उदयसरणिः कल्पवल्ली कवीनां कन्दर्पारेः प्रियसहचरी कल्मषाणां निहन्त्री काञ्चीदेशं तिलकयति सा कापि कारुण्यसीमा ऊरीकुर्वन् उरसिजतटे चातुरीं भूधराणां पातोजानां नयनयुगले पारिपन्त्यं वितन्वन् कम्पातीरे विहरति रुचा मोगयन् मेघशैलीं कोकद्वेषं शिरसि कलयन् कोऽपि विद्या विशेषः काञ्चीलीला परिचयवती कापि तापि च लक्ष्मीः जाड्यारण्ये हुतवहशिका जन्मभूमि कृपायाः माकन्दश्रीर्मधुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्मती कापि विद्या सेतुर्मातर्मरकतमयः भक्तिभाजां भवाब्दौ लीलालोला कुवलयमयी मान्मती वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि कालाञ्जनाली मत्कं दुःखं शिथिलयतु ते मञ्जुलापाङ्गमाला व्यावृण्वाणाः कुवलयदल प्रक्रिया वैरमुद्रां व्याकुर्वाण मनसि जमः राजसाम्राज्यलक्ष्मीं काञ्चीलीला विहृतिरसिके काङ्क्षितं न क्रियासुः बन्धच्छेदे तव नियमिनां बद्धदीक्षाः कटाक्षाः कालाम्बोधे शशिरुचिदलं कैतकं दर्शयन्ति मध्ये सौदामिनी मधुलिकां मालिकां राजयन्ति हंसारावं विकचकमले मञ्जुमुल्लासयन्ति कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः चित्रं चित्रं निजमृदुतया भर्त्सयन् पल्लवालीं पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजां जातशैलान् न तु जलनिदेहे स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मे ताम्राम्बोजं जलदनिकटे तत्र बन्दूकपुष्पं तस्मिन् मल्ली कुसुमसुषमां तत्र वीणा निनादं व्यावृण्वाणा सुकृतलहरी कापि काञ्ची नगर्याम् ऐशानी सा कलयति तराम् ऐन्द्रजालं विलासम् आहारांशं त्रिदयसदसाम् आश्रये चातकानाम् आकाशोपर्यपि च कलयन् आलयं तुङ्गमेषाम् कम्पातीरे विहरति तरां कामधेनुः कवीनां मन्दस्मेरो मदननिगम प्रक्रिया सम्प्रदायः आर्द्रीभूतैः अविरलकृपैः आतलीला विलासैः आस्थापूर्णैः अधिकचपलैः
अञ्चिताम्बोजशिल्पैः कान्तैर्लक्ष्मीललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः आदून्वन्त्यै तरलनयनैः आङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आत्तकाञ्चीपुरायै आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै दूरं वाचां त्रिदशसदसां दुःखसिन्धोस्तरित्रं मोहक्ष्वेलक्षितिरुहवने क्रूरदारं कुटारं कम्पातीरप्रणयिकविभिः वर्णितोद्यच्चरित्रं शान्त्यै सेवे सकलविपदां शाङ्करं तत्कळत्रं खण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातिभश्री शुण्डीरत्वं निजपदजुषां शून्यतन्द्रं दिशन्ति तुण्डीराख्यै महति विषये स्वर्णवृष्टिप्रदात्री चण्डीदेवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातो भवति स गृही पूरुषो मेरुदन्वा यदृक्कोणे मदननिगम प्राभवं बोभवीति यत्प्रीत्यैव त्रिजगदधिपः जृम्भते किम्पचाणः कम्पातीरे सजयति महान् कश्चिदोजो विशेषः धन्या धन्या गतिरिह गिरां देवी कामाक्षि यन्मे निन्द्यां विन्द्यात् सपदि जडतां कल्मषादुन्मिषन्तीं साध्वी माध्वी रसमधुरता भञ्जिनी मञ्जुरीतिः वाणी वेणी जटिति वृणुतात् स्वर्धुनी स्पर्धिनी मां यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्याः पीठी सततशिशिरा श्रीकरैर्माकरन्दैः यस्याः पेटिश्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि एका माता सकलजगतां ईयुषी ध्यानमुद्राम् एकाम्रादीश्वरचरणयोः एकतानां समिन्दे ताटङ्कोऽन्यन्मणिगणरुचा ताम्रकर्णप्रदेशा तारुण्यश्रीस्तबकिततनुः तापसी कापि बाला दन्ता दन्ति प्रकटनकरी दन्तिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मत्नति मन्दहासैः अङ्कुराभ्यां मनसि जतरोः अङ्कितो रागाकुचाभ्याम् अन्तः काञ्चि स्फुरति जगताम् आदिमा कापि माता त्र्यम्बककुटुम्बिनीं त्रिपुरसुन्दरीं इन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकां बनन्ति विबुधोत्तमा विहृतिमेव कामाक्षिते महामुनिमनोनटी महितरम्यकम्पातटी कुटीरकविहारिणी कुटिलबोधसंहारिणी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभूतये शाङ्करी जडाः प्रकृतिनिर्धना जनविलोचना रुन्तुदा
नराजननि वीक्षणं क्षणमवाप्य कामाक्षि ते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी विभूतिषु विडम्बनां वपुषि मान्मतीं प्रक्रियां धनस्तनतटस्फुट स्फुरितकञ्चुली चञ्चली कृतत्रिपुरशासना सुजनशीलितोपासना दृशो सरणिमश्रुते मम कदानु काञ्चीपुरे परापरमयोगिनां मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरी निरूढकरुणाजरी निखिललोकरक्षाकरी मनःपतदवीयसी मदनशासन प्रेयसी महागुणगरीयसी मम दृशोस्तु नेदीयसी धनेन न रमामहे कलजनान्न सेवामहे न चापालमयामहे भवभयान्न दूयामहे स्थिरां तनुमहेतरां मनसि किञ्च काञ्चीरत स्मरान्तककुटुम्बिनी चरणपल्लवोपासनां सुराः परिजना वपुः मनसि जाय वैरायते त्रिविष्टपणितम्बिनी कुचतटी च केलीगिरिः गिरः सुरभयो वयः तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणं निपतितस्य कामाक्षि ते पवित्रय जगत्त्रयी विबुधबोधजीवातुभिः पुरत्रय विमर्दिनः पुलककञ्चुलिदायिभिः भवक्षय विचक्षणैः व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षि मां कदा कलितकेलनाः करुणयैव काञ्चीपुरे कलाय मुकुलद्विषः शुभकदम्बपूर्णाङ्कुराः पयोदरबरालसाः कविजनेषु ते बन्धुराः पचेलिमकृपारसाः परिपतन्ति मार्गे दृशोः अशोद्यमचलोद्भवं हृदयनन्दनं देहिनाम् अनर्गमधिकाञ्चितत् किमपि रत्नमुद्योतते अनेन समलङ्कृता जयति शङ्कराङ्कस्थली कदास्य मम मानसं व्रजति पेटिका विभ्रमं परामृतजरीप्लुता जयति नित्यमन्तञ्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोश्रिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी तमो विपिनदाविनं सततमेव काञ्चीपुरे विहाररसिका परा परमसंविदुर्वीरुहे कटाक्षनिगलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवि चामुण्डिका त्वमेव परमातृका त्वमपि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनी प्रातिभ प्रदात्रि परमेश्वरे त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसङ्गिनी त्रिक्षणे त्रिशक्तिमयि वीक्षणं मयि निदेहि कामाक्षि ते मनोमधुकरोत्सवं विदधति मनीषाजुषं स्वयं प्रभव वैकरी विपिनवीतिकालम्बिनी अहो शिशिरिता कृपा मधुरसेन कम्पातटे चराचरविदायिनी चलति कापि चिन्मञ्जरी
कलावती कलाभृतो मुकुटसीम्नि लीलावती स्पृहावती महेश्वरे भुवनमोहने भास्वती प्रभावती रमे सदा महितरूपशोभावती त्वरावती परे सतां गुरुकृपाम्बुधारावती त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव करकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दश दिशां निशाकर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये जय जगदम्बिके हरकुटुम्बिनी वक्त्ररुचा जितशरदम्बुजे गणविडम्बिनी केशरुचा परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविदो जडिमडम्बरताण्डविनः भुवनजननी भूषा भूतचन्द्रे नमस्ते कलुषशमनी कम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयी पाशच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्ची पुरमणिविपञ्ची लयजरी शिरः कंपा कंपा वसतिरनुकंपा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटनसाक्षी विहरतात् समरविजयकोटि साधकानन्ददाटी मृदगुणुपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिताजाण्डकोटि परमशिववधूटी पातु मां कामकोटि इमं परवरप्रदं प्रकृतिपेशलं पावनं परापरचिदाकृति प्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन्नम्बिकां जपैरलमलं मकैः अधिकदेहसंशोषणैः स्तवं पठति नित्यदा मनसि भावयन्नम्बिकां जपैरलमलं मकैः अधिकदेहसंशोषणैः इति स्तुतिशतकं सम्पूर्णं श्रीगुरुभ्यो नमः।